श्री ओम नमो भगवते वासुदेवाय। ओम कृष्णं नारायणं वंदे कृष्णं वंदे व्रजप्रियं कृष्णद्वैपायनो वंदे कृष्णं वंदे पथासुतं। प्रथमोऽध्यायः देवर्षि नारद की भक्ति से भेंट। प्रथम ओम सच्चिदानंद रूपायो विश्वोत्पत्त्याति हेतवे। सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे। तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं। यं प्रव्रजन्तमनुपेतमपेतकृत्यं। द्वैपायनो विरहका तरयाजुहाव। द्वैपायनो विरहका तरयाजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुस्। पुत्रेति तन्मयतया तरवोऽभिनेदुस्। तं सर्वभूतहृदयं मुनिमानतोऽस्मि। तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीन। नैमिषे सूतमासीन। मभिवाद्य महामतिं। मभिवाद्य महामतिं। कथामृतरसास्वादकुशलः शौनको ब्रवीत्। कथामृतरसास्वादकुशलः शौनको ब्रवीत्। शौनक उवाच। शौनक उवाच। अज्ञानध्वान्तविध्वंस। अज्ञानध्वान्तविध्वंस। कोटिसूर्यसमप्रभा। कोटिसूर्यसमप्रभा। सूताख्याहि कथासारं। सूताख्याहि कथासारं। मम कर्णरसायनं। मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो। भक्तिज्ञानविरागाप्तो। विवेको वर्धते महान्। विवेको वर्धते महान्। मायामोह निरासस्य। मायामोह निरासस्य। मायामोह निरासस्य। मायामोह निरासस्य। वैष्णवैः क्रियते कथम्। वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो। इह घोरे कलौ प्रायो। जीवाश्चासुरतां गतः। जीवाश्चासुरतां गतः। क्लेशाक्रान्तस्य तस्यैव। क्लेशाक्रान्तस्य तस्यैव। शोधने किं परायणम्। शोधने किं परायणम्। श्रेयसां यद्भवेत् श्रेयः। श्रेयसां यद्भवेत् श्रेयः। पावनानां च पावनम्। पावनानां च पावनम्। कृष्णप्राप्तिकरं शाश्वत्। कृष्णप्राप्तिकरं शाश्वत्। साधनं तद्वदाधुना। साधनं तद्वदाधुना। चिन्तामणिरलोकसुखं। चिन्तामणिरलोकसुखं। सुरद्रुः स्वर्गसम्पदम्। सुरद्रुः स्वर्गसम्पदम्। प्रयच्छति गुरुः प्रीतो। प्रयच्छति गुरुः प्रीतो। वैकुण्ठं योगि दुर्लभम्। वैकुण्ठं योगि दुर्लभम्। सूतुवाच। सूतुवाच। उवाच। प्रीतिः शौनकचित्ते ते। प्रीतिः शौनकचित्ते ते। यतो वच्मि विचार्य च। यतो वच्मि विचार्य च। सर्वसिद्धान्तनिष्पन्नं। सर्वसिद्धान्तनिष्पन्नं। संसारभयनाशनं। संसारभयनाशनं। भक्तियोगवर्धनं यच्च। भक्तियोगवर्धनं यच्च। कृष्णसन्तोषहेतुकं। कृष्णसन्तोषहेतुकं। तदहं ते विधास्यामि। तदहं ते विधास्यामि। सावधानतया शृणु। सावधानतया शृणु। कालव्यालमुखग्रास। कालव्यालमुखग्रास। त्रासनिर्णासहेतवे। त्रासनिर्णासहेतवे। श्रीमद्भागवतं शास्त्रं। श्रीमद्भागवतं शास्त्रं। कलौ कीरेण भाषितं। कलौ कीरेण भाषितं। एतस्मात् परं किञ्चिन्। एतस्मात् परं किञ्चिन्। एतस्मात् परं किञ्चिन्। एतस्मात् परं किञ्चिन्। मनः शुद्ध्यै न विद्यते। मनः शुद्ध्यै न विद्यते। जन्मान्तरे भवेत् पुण्यं। जन्मान्तरे भवेत् पुण्यं। तदा भागवतं लभेत्। तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं। परीक्षिते कथां वक्तुं। सभायां संस्थिते सुखे। सभायां संस्थिते सुखे। सुधाकुम्भं गृहीत्वैव। सुधाकुम्भं गृहीत्वैव। देवास्तत्र समागमन्। देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे। सुखं नत्वा वदन् सर्वे। स्वकार्यकुशलासुराः। स्वकार्यकुशलासुराः। कथासुधां प्रयच्छस्व। कथासुधां प्रयच्छस्व। गृहीत्वैव सुधामिमां। गृहीत्वैव सुधामिमां। एवं विनिमये जाते। एवं विनिमये जाते। सुधाराज्ञां प्रपीयतां। सुधाराज्ञां प्रपीयतां। प्रपास्यामो वयं सर्वे। प्रपास्यामो वयं सर्वे। श्रीमद्भागवतामृतं। श्रीमद्भागवतामृतं। क्व सुधा क्व कथा लोके। क्व सुधा क्व कथा लोके। क्व काचः क्व मणिर्महान्। क्व काचः क्व मणिर्महान्। ब्रह्मरातो विचार्यैवं। ब्रह्मरातो विचार्यैवं। तदा देवाञ्जहसः। तदा देवाञ्जहसः। अभक्तांस्तांश्च विज्ञाय। अभक्तांस्तांश्च विज्ञाय। न ददौ स कथामृतं। न ददौ स कथामृतं। श्रीमद्भागवती वार्ता। श्रीमद्भागवती वार्ता। सुराणामपि दुर्लभा। सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य। राज्ञो मोक्षं तथा वीक्ष्य। पुराधातापि विस्मितः। पुराधातापि विस्मितः। सत्यलोके तुलां बद्ध्वा। सत्यलोके तुलां बद्ध्वा। तोलयत् साधनान्यजः। तोलयत् साधनान्यजः। लघून्यानि जातानि। लघून्यन्यानि जातानि। गौरवेण इदं महत्। गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे। तदा ऋषिगणाः सर्वे। विस्मयं परमं ययुः। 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 मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत्। सप्ताहेन श्रुतं चैतत्। सर्वथा मुक्तिदायकम्। सर्वथा मुक्तिदायकम्। सनकाद्यैः पुरा प्रोक्तम्। सनकाद्यैः पुरा प्रोक्तम्। नारदाय दयापरैः। नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात्। यद्यपि ब्रह्मसम्बन्धात्। क्षुतमेतत् सुरर्षिणा। क्षुतमेतत् सुरर्षिणा। सप्ताहश्रवणविधि। सप्ताहश्रवणविधि। कुमारैस्तस्य भाषितः। कुमारैस्तस्य भाषितः। शौनक उवाच। शौनक उवाच। लोकविग्रहमुक्तस्य। लोकविग्रहमुक्तस्य। नारदस्य स्थिरस्य च। नारदस्य स्थिरस्य च। विधिस्रवे कुतः प्रीतिः। विधिस्रवे कुतः प्रीतिः। संयोगः कुत्र तैः सह। संयोगः कुत्र तैः सह। सूत उवाच। सूत उवाच। अत्र ते कीर्तयिष्यामि। अत्र ते कीर्तयिष्यामि। भक्तियुक्तं कथानकम्। भक्तियुक्तं कथानकम्। सुखेन मम यत्प्रोक्तं। सुखेन मम यत्प्रोक्तं। रहस्यं विचार्य च। रहस्यं विचार्य च। एकदा हि विशालायां। एकदा हि विशालायां। चत्वार ऋषयो मला। चत्वार ऋषयो मला। सत्संगार्थं समायात। सत्संगार्थं समायात। ददृशोस्तत्र नारद। ददृशोस्तत्र नारदम्। तदृशोस्तत्र नारदम्। तदृशोस्तत्र नारदम्। कुमारा ऊचुः। कुमारा ऊचुः। कथं ब्रह्मणदीनमुखः कुतश्चिन्तातुरो भवान्। कथं ब्रह्मणदीनमुखः कुतश्चिन्तातुरो भवान्। त्वरितं गम्यते कुत्र कुतश्चागमनं तव। त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि। इदानीं शून्यचित्तोऽसि। गतवित्तो यथा जनः। गतवित्तो यथा जनः। तवेदं मुक्तसङ्गस्य। तवेदं मुक्तसङ्गस्य। नोचितं वद कारणम्। नोचितं वद कारणम्। नारद उवाच। नारद उवाच। अहं तु पृथिवीं यातो। अहं तु पृथिवीं यातो। ज्ञात्वा सर्वोत्तमामिति। ज्ञात्वा सर्वोत्तमामिति। पुष्करं च प्रयागं च। पुष्करं च प्रयागं च। काशीं गोदावरीं तथा। काशीं गोदावरीं तथा। हरिक्षेत्रं कुरुक्षेत्रं। हरिक्षेत्रं कुरुक्षेत्रं। श्रीरङ्गं सेतुबन्धनं। श्रीरङ्गं सेतुबन्धनं। एवमादिषु तीर्थेषु। एवमादिषु तीर्थेषु। भ्रममाणयितस्ततः। भ्रममाणयितस्ततः। नापश्यं कुत्रचिच्छर्म। नापश्यं कुत्रचिच्छर्म। मनः सन्तोषकारकं। मनः सन्तोषकारकं। कलिना धर्ममित्रेण। कलिना धर्ममित्रेण। धरेयं बाधिताधुना। धरेयं बाधिताधुना। सत्यं नास्ति तपः शौचं। सत्यं नास्ति तपः शौचं। दयादानं न विद्यते। दयादानं न विद्यते। उदरं भरिणो जीवा। उदरं हरिणो जीव वराकाकूटभाषिणः वराकाकूटभाषिणः मन्दासुमन्दमतयो मन्दासुमन्दमतयो मन्दभाग्यायुपद्रुता मन्दभाग्यायुपद्रुता पाखण्डनिरता सन्तो विरक्ता सत्परिग्रह तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम् आश्रमायवनैरुद्रास् तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम् अष्टशूला जनपदा शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलेर्दोषान् पर्यटनमनीमहम् यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरा एका तु तरुणी तत्र विषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्ता वचने तनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयो पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः बीज्यमाना सतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भो भो साधो क्षणं तिष्ठ। मच्चिन्तामपि नाशय। मच्चिन्तामपि नाशय। दर्शनं तव लोकस्य। दर्शनं तव लोकस्य। सर्वथा घहरं परम्। सर्वथा घहरं परम्। बहुधा तव वाक्येन। बहुधा तव वाक्येन। दुःखशान्तिर्भविष्यति। दुःखशान्तिर्भविष्यति। यदा भाग्यं भवेद्भूरि। यदा भाग्यं भवेद्भूरि। भवतो दर्शनं तदा। भवतो दर्शनं तदा। भवतो दर्शनं तदा। भवतो दर्शनं तदा। नारद उवाच। नारद उवाच। कासि त्वं का विमौ चेमा। कासि त्वं का विमौ चेमा। नार्यः का पद्मलोचना। नार्यः का पद्मलोचना। वद देवि सविस्तारं। वद देवि सविस्तारं। स्वस्य दुःखस्य कारणं। स्वस्य दुःखस्य कारणं। बालोवाच। बालोवाच। अहं भक्तिरिति ख्याता। अहं भक्तिरिति ख्याता। इमौ मे तनयौ मतौ। इमौ मे तनयौ मतौ। ज्ञानवैराग्यनामानौ। ज्ञानवैराग्यनामानौ। कालयोगेन जर्जरौ। कालयोगेन जर्जरौ। गङ्गाद्या सरितश्चेमा। गङ्गाद्या सरितश्चेमा। मत्सेवार्थं समागता। मत्सेवार्थं समागता। तथापि न च मे श्रेयः। तथापि न च मे श्रेयः। सेविताया सुरैरपि। सेविताया सुरैरपि। इदानीं शृणु मद्वार्ताम्। इदानीं शृणु मद्वार्ताम्। सचित्तस्त्वं तपोधन। सचितस्त्वं तपोधन। वार्तां मे वितताप्यस्ति। वार्तां मे वितताप्यस्ति। तां श्रुत्वा सुखमावह। तां श्रुत्वा सुखमावह। उत्पन्ना द्रविणे साहं। उत्पन्ना द्रविणे साहं। वृद्धिं कर्णाटके गता। वृद्धिं कर्णाटके गता। क्वचित् क्वचित् महाराष्ट्रे। क्वचित् क्वचित् महाराष्ट्रे। गुर्जरे जीर्णतां गता। गुर्जरे जीर्णतां गता। तत्र घोरकलेर्योगात्। तत्र घोरकलेर्योगात्। पाखण्डैः खण्डिताङ्गका। पाखण्डैः खण्डिताङ्गका। दुर्बला दुर्बलाहं चिरं याता। दुर्बलाहं चिरं याता। पुत्राभ्यां सह मन्दताम्। पुत्राभ्यां सह मन्दताम्। वृन्दावनं पुनः प्राप्य। वृन्दावनं पुनः प्राप्य। नवीनेव सुरूपिणे। नवीनेव सुरूपिणे। जाताहं युवती सम्यक्। जाताहं युवती सम्यक्। श्रेष्ठरूपा तु साम्प्रतम्। श्रेष्ठरूपा तु साम्प्रतम्। इमौ तु सायितावत्र। इमौ तु सायितावत्र। सुतौ मे क्लिश्ययतः श्रमात्। सुतौ मे क्लिश्यतः श्रमात्। इदं स्थानं परित्यज्य। इदं स्थानं परित्यज्य। विदेशं गम्यते मया। विदेशं गम्यते मया। जर्ठत्वं समायातौ। जर्ठत्वं समायातौ। तेन दुःखेन दुःखिता। तेन दुःखेन दुःखिता। साहं तु तरुणी कसमात्। साहं तु तरुणी कसमात्। सुतौ वृद्धा विमौ कुतः। सुतौ वृद्धा विमौ कुतः। त्रयाणां सहचारित्वा। त्रयाणां सहचारित्वात्। वैपरीत्यां कुतः स्थितां। वैपरीत्यं कुतः स्थितः। घटते जर्ठा माता। घटते जर्ठा माता। तरुणौ तनयाविति। तरुणौ तनयाविति। अतः शोचामि चात्मानं। अतः शोचामि चात्मानं। विस्मयाविष्टमानसा। विस्मयाविष्टमानसा। वद योगनिधे धीमन्। वद योगनिधे श्रीमन्। कारणं चात्र किं भवेत्। कारणं चात्र किं भवेत्। नारद उवाच। नारद उवाच। ज्ञानेनात्मनि पश्यामि। ज्ञानेनात्मनि पश्यामि। सर्वमेतत्त्वानघे। सर्वमेतत्त्वनामने। न विषादस्त्वया कार्यो। न विषादस्त्वया कार्यो। हरिः सन्ते करिष्यति। हरिः सन्ते करिष्यति। सूत उवाच। सूत उवाच। क्षणमात्रेण तज्ज्ञात्वा वाक्ये मुचे मुनीश्वरः नारद उवाच। शृणुष्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठ्यदुष्कर्मकारिणः इह सन्तो विसीदन्ति प्रहिष्यन्ति य साधवः दत्ते धैर्यं तु यो धीमान् सधीरा पण्डितोत्थवा अस्पृश्यान्वलोक्येयं शेषभारकरीधर वरसे वरसे क्रमाज्जाता मङ्गलं नापि दृश्यते नात्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वां तरुणी नव धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौग्राहका भावान् जरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयो भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिः कलिः प्रवृत्ते तु कलौ सर्व सारः कुत्र गतो महान् करुणापरेण हरिणाप्यधर्मः कथमीक्षते करुणापरेण हरिणाप्यधर्मः कथमीक्षते इमं मे संशयं छिन्धि त्वद्वाच्या सुखितास्म्यहम् नारद उवाच। यदि पृष्टस्त्वया बाले प्रेमता श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् स्वां कृत्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवच्छरणं गतः न मया मरणीयोऽयं सारङ्ग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते साम्यात् कलौ केशव कीर्तनात् कलौ केशव कीर्तनात् एकाकारं कलिं दृष्ट्वा विष्णुर सारवत्सारनीसरं नीरसं सारवत्सारनीरसं विष्णुराता स्थापितवान्। ततः स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कर्णलोभेन कथासारस्ततो गतः ततो गतः तथारारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिकारौरवाजना तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभ तृष्णव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चाज्ययाल्लोभाद् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतम् पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्षा मुक्तिसाधने नहि वैष्णवता कुत्र सम्प्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्ष सहते निकटे स्थितः। श्रुत्वाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक। भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम्। जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं च कलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। श्री पद्मपुराणे उत्तराखंडे श्रीमद्भागवत माहात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः। बोले वृंदावन बिहारी लाल की जय। यदि आप भी भागवत कथा का मूल पाठ पढ़ना, लिखना, बोलना सीखना चाहते हैं तो हमारे साथ जुड़िए, आपको लगातार जानकारी देते रहेंगे।